ईपीजी पाठशालायाम् अत्र भवतां समेषां स्वागतं सुस्वागतं। सर्वेभ्यो नमो नमः, शुभाभिनन्दनं च। मम नाम डॉक्टर विष्णुपद महापात्रो अस्ति। श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे न्याय विभागे कार्यरतो अस्मि। मत्कृते निर्धारित पाठ्यक्रम विद्यते। न्याय सिद्धांत मुक्तावल्या प्रत्यक्षखण्डः। तत्र प्रत्यक्षखण्डेषु विशेषतः पदार्थोद्देश्य प्रकरणम्। तत्र पदार्थ उद्देश्य प्रकरणे अस्माभिः पठितः पाठितश्च न्याय वैशेषिक तंत्रे ये सप्तपदार्थाः सन्ति तेषां सप्तपदार्थानां स्वरूपम् अत्र प्रकाशितं। तदनन्तरं तु पदार्थानां यत् साधर्म्यं वैधर्म्यं विद्यते तेषां साधर्म्य वैधर्म्य स्वरूपाणामपि प्रकाशनम् अस्माभिः कृतम्। तत्र साधर्म्य वैधर्म्य निरूपणे पारिमण्डल्य भिन्नानां कारणत्वम् उदाहृतम् इति यत् परमाणु परिमाणस्य कारणत्वं नास्ति इति, अर्थात् परमाणु परिमाणं परित्यज्य अन्येषां कारणत्वं साधर्म्यं, परमाणु परिमाणस्य अकारणत्वं च साधर्म्यं, कारणत्वं च वैधर्म्यम् इति मुक्तावलिकारस्य मतं मनसि निधाय तत्र पूर्वपाठे अस्माभिः कारणस्य यत् सामान्य लक्षणं भट्टाचार्यै उपपादितं तत्रापि समवायिकारणम् असमवायिकारणं निमित्तं कारणं च इति यत् कारणत्रैविध्यं विद्यते तेषां कारणानां स्वरूपमपि अत्र प्रकाशितं। सम्प्रति तु यानि नवद्रव्याणि विद्यन्ते तेषां नवद्रव्याणां किं साधर्म्यं किंच वैधर्म्यम् इति विषयं स्वीकृत्य अत्र किंचित् उपस्थाप्यते। तत्र साधर्म्यं नाम समानो धर्मः येषां ते सधर्माणः तेषां भाव साधर्म्यं, विरुद्धो धर्म येषां ते विधर्माणः तेषां भाव वैधर्म्यमिति साधर्म्य वैधर्म्ययोः व्युत्पत्ति मुक्तावलिकारै सप्तानामपि साधर्म्यं ज्ञेयत्वादिकमुच्यते इति कारिका व्याख्यानावसरे प्रकाशिता। तादृशीं व्युत्पत्तिं मनसि निधाय सम्प्रति ये सप्तपदार्थाः सन्ति तेषु सप्तपदार्थेषु प्रथमपदार्थः द्रव्यं भवति। तस्य द्रव्यस्य सामान्य लक्षणं भवति गुणाश्रयत्वं, क्रियाश्रयत्वं, समवायिकारणत्वं, द्रव्यत्व जातिमत्वं वा इति लक्षणं पुरस्कृत्य तत्र पृथ्वी जल तेज वायु आकाश काल दिक् आत्म मनांसि इति नवप्रकारकं द्रव्य विभागः मुक्तावलिकारैः प्रदर्शितः। उक्तं च कारिकावल्यां खित्यप्तेज मरुद्व्योम काल दिग्देहिनो मनः न्याय वैशेषिक तंत्रे पृथिव्यादि भेदेन नवद्रव्याणि विद्यन्ते तेषां नवद्रव्याणां किं साधर्म्यं किंच वैधर्म्यम् इति जिज्ञासायाम् आदौ कारिकामुखेन प्रस्तौति विश्वनाथः। खित्यादीनां नवानां तु द्रव्यत्वं गुणयोगिता, अर्थात् नवद्रव्याणाम् एकमेव साधर्म्यं द्रव्यत्वं गुणाश्रयत्वं च, अर्थात् द्रव्यत्वं समवाय संबंधेन द्रव्येव तिष्ठति, गुणयोगित्वं नाम गुणाश्रयत्वं। चतुर्विंशति संख्याकाः ये गुणाः सन्ति तेपि समवाय संबंधेन द्रव्येव तिष्ठन्ति। अतः खित्यादीनां नवानां तु द्रव्यत्वं गुणयोगिता इति या कारिका प्रदर्शिता तस्याः कारिकायाः व्याख्यानावसरे मुक्तावलिकारै इत्थम् उपपादितं। पृथिव्यादि नवद्रव्याणां द्रव्यत्वं गुणाश्रयत्वं च साधर्म्यमिति। अन्यत्र नित्यद्रव्येभ्यो आश्रितत्वं निहच्यते, खित्यादीनां नवानां तु द्रव्यत्वं गुणयोगिता। अत्र अन्यत्र नित्यद्रव्येभ्यो आश्रितत्वं योच्यते इति कथनेन अस्माभिः ज्ञायते नित्यद्रव्यं परित्यज्य अन्येषाम् अनित्यद्रव्याणाम् आश्रितत्वमपि साधर्म्यं विद्यते। एतेन ज्ञायते खलु नित्यानित्य नवानां द्रव्याणाम् अर्थात समेषां द्रव्याणां
साधर्म्यम द्रव्यत्वम गुणाश्रयत्वम, परंतु नित्य द्रव्यम परित्यज्य अन्येषाम अनित्य द्रव्याणाम आश्रितत्वम साधर्म्यम इति। पुनश्च उच्यते तत्र मूर्त द्रव्याणि अपि भवन्ति, भूत द्रव्याणि अपि भवन्ति। मूर्तत्वं नाम क्रियावत्वं, तर्हि क्रियावत् द्रव्याणि तत्र पञ्च भवन्ति। तानि च पृथ्वी जल तेज वायु मनांसीति। येषु पञ्चद्रव्येषु एव क्रिया समवाय संबंधेन तिष्ठति। यद्यपि गुणाश्रयत्वं समेषु द्रव्येषु तिष्ठति, परन्तु क्रियाश्रयत्वम् आकाशादौ नाम आकाशकाल दिगात्मसु नैव तिष्ठति इति कृत्वा क्रियाश्रयत्वं नवद्रव्याणां साधर्म्यं तैः न प्रतिपादितम्, अपितु पृथ्वी जल तेज वायु मनसां साधर्म्यं मूर्तत्वं क्रियावत्वम् इति भासितम् विश्वनाथैः। तथा च उक्तं कारिकायां क्षितिर्जलं तथा तेजो पवनो मन एव च परापरत्वमूर्तत्व क्रिया वेगाश्रया अमी। एवञ्च यथा मूर्तत्वम् एतेषां पञ्चानां साधर्म्यं विद्यते, तथैव परत्वम् अपरत्वम् अपि एतेषां पञ्चानां साधर्म्यं विद्यते। कारिकायाः यदि व्याख्यानम् अस्माभिः अवलोक्यते तर्हि पृथ्वी जल तेज वायु मनसां पञ्चद्रव्याणां परत्वम् अपरत्वम् क्रियावत्वम् मूर्तत्वम् वेगाश्रयत्वं च साधर्म्यं विद्यते इति निश्चप्रदं वक्तुं शक्यते। एतदनन्तरम् उच्यते आकाशकाल दिग आत्मनां साधर्म्यम् उच्यते कालकात्म दिशां सर्वगतत्वं च परमं महत्। अर्थात कालस्य खम आकाशं भवति, कालस्य आकाशस्य आत्मनः दिशाद्रव्यस्य च अर्थात दिग्द्रव्यस्य च साधर्म्यं सर्वगतत्वं परम महत् परिमाणवत्वं च। कारिकायां तै उक्तं कालकात्म दिशां सर्वगतत्वं परमं महत्। सर्वगतत्वं नाम सर्वद्रव्य संयोगित्वम् अर्थात विभुत्वम्। आकाश काल दिग आत्मनां द्रव्याणां चतुर्णां सर्वगतत्वं साधर्म्यं परम महत् परिमाणवत्वं च साधर्म्यं। यतो हि एतानि द्रव्याणि विभु परिमाणवत्वानि सन्ति वैशेषिक तंत्रे। एतदनन्तरं तु क्षित्यादि द्रव्याणां किं साधर्म्यम् इति जिज्ञासायाम् उच्यते। क्षित्यादि पंचभूतानि चत्वारि स्पर्शवन्ति हि, अर्थात क्षित्यादि पंचद्रव्याणां क्षिति जल तेज वायु आकाशानाम् इति पंचद्रव्याणां भूतत्वं साधर्म्यम्। यतो हि एतानि द्रव्याणि भूतानि सन्ति। भूतत्वं नाम वैरिन्द्रियग्राह्य विशेष गुणवत्वम् अथवा आत्मभिन्नत्वे सति विशेष गुणवत्वं भूतत्वम्। विशेष गुणास्तु पृथ्वी जल तेज वायु आकाश आत्मनि एव समवाय संबंधेन तिष्ठन्ति। तत्र के विशेष गुणा इति जिज्ञासायां कारिकामुखेन तै गुणप्रकरणे उपपादितं बुद्ध्यादि षट्कं स्पर्शान्ता स्नेह सांसिद्धिको द्रवः अदृष्ट भावना शब्दा अमिवैशेषिका गुणः। यदि क्षित्यादि षड्द्रव्येषु विशेष गुणः तिष्ठन्ति, परन्तु तत्र आत्मं परित्यज्य अन्येषु पंचद्रव्येषु नाम पृथ्वी जल तेज वायु आकाशेषु पंचसु समवाय संबंधेन विशेष गुणा तिष्ठन्ति। आकाशे तु केवलं शब्द एव विशेष गुणः। पृथिव्यादौ तु रूपस्यापि विशेष गुणत्वं, गन्धस्यापि विशेष गुणत्वं, स्पर्शस्यापि विशेष गुणत्वं। रूपरस गन्ध स्पर्शादयोपि अत्र तिष्ठन्ति। अतः यद्यपि वायु रूपं नास्ति तथापि तत्र स्पर्श विद्यते, जले गन्धो नास्ति तथापि तत्र स्नेहो विद्यते, तेजसि च रूपमपि अस्ति स्पर्शोपि अस्ति। अतः एतेषां पंचानां पृथ्वी जल तेज वायु आकाशानां भूतत्वं साधर्म्यं प्रतिपादितम्। तत्र पृथिव्यादि चतुष्टये नाम पृथ्वी जल तेज वायुषु स्पर्शवत्वं साधर्म्यं विद्यते। यतो हि एतेषु चतुर्षु द्रव्येषु
समवाय संबंधेन स्पर्श तिष्ठति, तत्रापि शीत स्पर्श जले तिष्ठति, उष्ण स्पर्शश्च तेजसि तिष्ठति, अनुष्णाशीत स्पर्शस्तु पृथिव्यां वायौ च तिष्ठति। परन्तु अनयो भेदो अपि अस्ति। पाकज अनुष्णाशीत स्पर्शः पृथिव्याम्, अपाकज अनुष्णाशीत स्पर्शः वायौ। एतत् सर्वम् आहत्य स्पर्शवत्वं पृथ्वी जल तेज वायुषु तिष्ठति इति स्पर्शवत्वम् एतेषां चतुर्णां द्रव्याणां साधर्म्यं विद्यते। एवञ्च एतेषां चतुर्णां द्रव्याणां परमाणुत एव सृष्टि भवति। अतएव उच्यते एतेषां चतुर्णाम् अन्यत् अपि किमपि साधर्म्यं विद्यते। तदर्थं कारिकामुखेन भक्ति विश्वनाथः द्रव्यारम्भः चतुर्षु स्यात् अथाकाश शरीरिणाम् अव्याप्य वृत्ति क्षणिको विशेष गुणयिष्यते। द्रव्यारम्भः चतुर्षु स्यात् एतेन ज्ञायते पृथ्वी परमाणुतः, जलीय परमाणुतः, तेजस परमाणुतः, वायुवीय परमाणुतः सृष्टिः संजायते। अतएव पृथ्वी निरूपण बेलायाम् अस्माभिः उच्यते गंध समवायिकान्तावच्छेदतया या पृथ्वीत्व जाति सिद्धिर्भवति सा च गंधवती पृथ्वी नित्यानित्य भेदेन द्विविधा भवति। नित्या पृथ्वी परमाणु रूपा भवति, अनित्या पृथ्वी कार्य रूपा भवति। तर्हि पृथ्वी परमाणुत एव सृष्टि भवति, तथैव जलीय परमाणुतः, तेजस परमाणुतः, वायवीय परमाणुतः सृष्टि संजायते। अतएव उच्यते द्रव्यारंभ चतुर्षु स्यात्। अतः द्रव्यारंभकत्वम् एतेषां चतुर्णां साधर्म्यम्। अर्थात पृथिव्यादि चतुर्णां द्रव्याणां यथा स्पर्शवत्वं साधर्म्यं तथैव द्रव्यारंभकत्वमपि साधर्म्यं विद्यते। आकाशात्मनो किं साधर्म्यम् इति जिज्ञासायाम् उच्यते अथाकाश शरीरिणाम् अव्याप्य वृत्ति क्षणिको विशेष गुणयिष्यते। अव्याप्य वृत्तित्वं, क्षणिकत्वं, विशेष गुणवत्वं च एतेषां साधर्म्यम्। अर्थात एतेषाम् आकाशात्मनां ये विशेष गुणाः सन्ति ज्ञानेच्छादयः, अर्थात आकाशस्य विशेष गुणः शब्दः, आत्मनः विशेष गुणः बुद्ध्यादि षट्कम्, एतेषां गुणानाम् अव्याप्य वृत्तित्वं, क्षणिकत्वं च कल्प्यते। अव्याप्य वृत्तिश्च सावच्छिन्न वृत्तिको भवति, क्षणिकत्वं च तृतीय क्षण ध्वंस प्रतियोगित्व रूपं भवति। अर्थात ज्ञानं प्रथम क्षणे उत्पद्यते, द्वितीय क्षणे तिष्ठति, तृतीय क्षणे च ज्ञानस्य नाशो भवति। एवञ्च शब्दस्यापि प्रथम क्षणे उत्पत्ति, द्वितीय क्षणे स्थिति, तृतीय क्षणे नाश भवति इति तृतीय क्षण ध्वंस प्रतियोगित्वम् आकाशात्मनां ये विशेष गुणाः विद्यन्ते तेषां तु क्षणिकत्वं स्वीक्रियते। अर्थात अव्याप्य वृत्ति क्षणिक विशेष गुणवत्वम् आकाशात्मनां साधर्म्यं भवति इति मुक्तावलिकारैः संसूचितम्। तत्र पृथिव्यादीनि त्रीणि द्रव्याणि विद्यन्ते। अर्थात पृथ्वी जल तेज इति त्रीणि यानि द्रव्याणि भवन्ति तेषां किं साधर्म्यम् इति जिज्ञासायाम् उच्यते। द्रवत्वत्वम् एतेषां द्रव्यत्रयाणां साधर्म्यम्। अर्थात द्रव्यत्रयस्य साधर्म्यं भवति द्रवत्वत्वम्, यतोहि नैमित्तिक द्रवत्वत्ता पृथिव्यां तेजसि च तिष्ठति, सांसिद्धिक द्रवत्वत्ता जले तिष्ठति इति कृत्वा पृथ्वी जल तेजसां द्रव्यत्रयस्य साधर्म्यं द्रवत्वत्वमपि गृह्यते। तत्र पृथ्वी जल तेजसां द्रवत्वत्वं यत् साधर्म्यं प्रतिपादितं तस्य साधर्म्यस्य व्याख्यानावसरे कारिकामुखेन निगदति विश्वनाथः रूपद्रवत्व प्रत्यक्ष योगिनः प्रथमाश्रय गुरुनिर्देश रसवती दयोर्नैमित्तिक द्रवः। अर्थात रूपवत्वं, द्रवत्वत्वं, प्रत्यक्ष योगित्वं च पृथ्वी जल तेजसां साधर्म्यं, यतोहि वायोः प्रत्यक्षं वैशेषिकानां मते न भवति। त्वगिन्द्रियलिङ्गेन
स्पर्शादिलिंगेन च वायोः सिद्धिर्भवति। अग्रे च वायु निरूपण प्रसंगे तयुक्तम स्पर्शादिलिंगकः, अर्थात स्पर्शादिलिंगेन वायोः अनुमितिर्भवति, शब्दलिंगेन च आकाशस्य अनुमितिर्भवति, एवं च ज्ञानादिलिंगेन च आत्मनो अनुमितिर्भवति, सुखादि साधनत्वेन मनसो अनुमितिर्भवति। अतः आकाशादीनाम् अनुमिति विषयत्वात् प्रत्यक्ष विषयत्वाभावाच्च पृथ्वी जल तेजसां प्रत्यक्ष जोगित्वं साधर्म्यम् उक्तम्। अन्येषां वायुवादीनां प्रत्यक्ष जोगित्वाभावात् तेषां प्रत्यक्ष जोगित्व साधर्म्यं नैव उक्तम्। अर्थात वायुवादीनां कृते तु प्रत्यक्ष जोगित्वं वैधर्म्यम्, एतेषां पृथ्वी जल तेजसां कृते तु प्रत्यक्ष जोगित्वं साधर्म्यम्। उरूपवत्वमपि समवाय संबंधेन अत्र द्रव्यत्रयेषु तिष्ठति। नाम पृथ्वी जल तेजसी एतेषु द्रव्येषु एव समवाय संबंधेन रूपानि तिष्ठन्ति। रूपं च सप्तविधं भवति, शुक्ल नील पीत रक्त हरित कपिश चित्र भेदात्। एवं च पृथ्वी जलयोः साधर्म्यं रसवत्वं, यतो हि षड्विधो रसः न्याय प्रस्थाने स्वीकृतो विद्यते। मधुर अम्ल अवण कटु कषाय तिक्त भेदेन तादृश षड्विध रसः समवाय संबंधेन पृथिव्यामेव तिष्ठति। मधुर रसस्तु जलेव तिष्ठति। अतएव पृथ्वी जलयोः साधर्म्यं रसवत्वं, नैमित्तिक द्रवत्वं तु पृथ्वी तेजसोः साधर्म्यं, यतो हि नैमित्तिक द्रवत्वत्ता पृथिव्यां तिष्ठति। यदा घृतादौ तेजसी सुवर्णे अनल संयोगेन तत्र द्रवत्वम् आयाति। अतएव सुवर्णात्मके तेजसी अपि द्रवत्वम् अस्ति इति कृत्वा नैमित्तिक द्रवत्वत्वं पृथ्वी तेजसोः साधर्म्यमिति तैः प्रतिपादितम्। एवं च गुरुत्ववत्ता अपि पृथ्वी जलयोः साधर्म्यम्। अनेन प्रकारेण तैः साधर्म्यं निरूप्य अत्र उक्तं रूपद्रवत्व प्रत्यक्ष योगिना प्रथमास्त्रय गुरुणि दे रसवती दयोर्नैमित्तिक द्रव इति। एतदनन्तरं पृथ्वी जल तेज वायु आकाश आत्मनां सन्नां किं साधर्म्यम् इति जिज्ञासाय मुच्यते। आत्मानो भूतवर्गाश्च विशेष गुणयोगिनः यदुक्तं यस्य साधर्म्यं वैधर्म्यम् इतरस्य तत्। आत्मनः भूतवर्गाश्च किं साधर्म्यम् इति जिज्ञासाय मुच्यते। विशेष गुणयोगित्वम् एतेषां सन्नां द्रव्याणां साधर्म्यम्, यतो हि ये 16 प्रकारकाः विशेष गुणाः सन्ति। नाम बुद्ध्यादि षट्कं स्पर्शन्ता स्नेह सांसिद्धिको द्रव अदृष्ट भावना शब्द अमी वैशेषिका गुणः, एते 16 संख्याकाः विशेष गुणा भवन्ति। एतेषां विशेष गुणानाम् अवस्थितिः तु समवाय संबंधेन पृथ्वी जल तेज वायु आकाशात्मसु भवति। अतएव एतेषां सन्नां पृथिव्यादि द्रव्याणां साधर्म्यं विशेष गुणवत्वम्। अनेन प्रकारेण तैः साधर्म्यमुक्तं। तत्र जिज्ञासा उदेति किं वैधर्म्यं भवति। तत्र उक्तं यदुक्तं यस्य साधर्म्यं वैधर्म्यम् इतरस्य तत्। यदि रूपवत्वं पृथिव्यादि त्रयाणां साधर्म्यं तर्हि रूपाभावत्वं वायुआदीनां साधर्म्यं, तर्हि वायुआदीनां कृते रूपवत्वं वैधर्म्यं, रूपाभावत्वं च पृथिव्यादि त्रयाणां कृते तु वैधर्म्यमिति अवधेयम्। एवं च विशेषगुणवत्वं पृथ्वी जल तेज वायु आकाश आत्मनां साधर्म्यं, तर्हि अन्येषां कृते तु विशेषगुणयोगित्वं वैधर्म्यम्। एवं च रसवत्वं पृथ्वी जलयोः साधर्म्यं यदि विद्यते तर्हि रसाभावत्वं पृथ्वी जलं परित्यज्य अन्येषां साधर्म्यं, रूपवत्वं रसवत्वं च वैधर्म्यम्, एवं रसाभावत्वं च पृथ्वी जलयोः वैधर्म्यम् अनेन प्रकारेण अवधेयम्। एतत् सर्वं प्रकाशनाय नाम साधन वैधर्म्य प्रकाशनाय
साधर्म्यम तु साक्षादेव कारिकामुखेन तयि प्रतिपादितम वैधर्म्य निरूपणार्थम तयि इत्थमेव उक्तम यदुक्तम यस्य साधर्म्यम वैधर्म्यम इतरस्यतात्। अर्थात जे गुणा जत्र सन्ति ते तेषां साधर्म्यम, जे गुणा न सन्ति ते तेषां वैधर्म्यमिति अवधेयम्। परंतु ये रूपादय चतुर्विंशति संख्या का गुणा भवन्ति ते गुणाः कुत्र कुत्र तिष्ठन्ति, तत्र कस्मिन् द्रव्ये कति संख्याकाः गुणाः भवन्ति इति जिज्ञासायां तत्र उच्यते। जगदीश तर्कालंकारैः तर्कामृत ग्रंथे वायोर्नवैका दशतेजसो गुणा जलक्षिति प्राणभृतां चतुर्दश दिक्कालयो पंच षडेव चांबरे महेश्वरष्टौ मनसस्तथैव च। अर्थात वायौ नवगुणाः सन्ति, तेजसी एकादश गुणाः सन्ति, जलक्षिति प्राणभृताम अर्थात आत्मनां चतुर्दश गुणवत्वं साधर्म्यम। अर्थात एतेषु द्रव्यत्रयेषु नाम पृथ्वी जल आत्मसु चतुर्दश गुणाः विद्यन्ते। दिक्कालयो पंचगुणा भवन्ति, दिक्कालयो विशेषगुणा न भवन्ति। अत्र केवलं संख्या परिमाण पृथक्त्व संयोग विभागः एते पंचगुणाः भवन्ति। तत्र पंचगुणेषु यदि शब्दगुणं योजयामः तर्हि संख्या परिमाण पृथक्त्व संयोग विभाग शब्दाः एते षड्गुणाः अंबरे अर्थात आकाशे भवन्ति। परमात्मनि मनसि च अष्टगुणा भवन्ति इति मनसि निधाय तत्र कारिकावलिकार लिखति स्पर्शादयष्टो वेगाख्य संस्कारो मरुतो गुणाः स्पर्शाद्यष्टो रूपवेगौ द्रवत्वं तेजो गुणाः स्पर्शादयष्टो वेगश्च गुरुत्वं च द्रवत्वकं रूपं रसस्तथा स्नेहो बालिन्येते चतुर्दश स्नेहहीना गंधजुता खितावेते चतुर्दश बुद्ध्यादि षटकं संख्यादि पंचकं भावना तथा धर्माधर्मौ गुणा एते ह्यात्मनस्यु चतुर्दश संख्यादि पंचकम काल दीसो शब्दश्च ते चखे संख्यादय पंचबुद्धि इच्छाजत्नोपि चेश्वरे परापरत्वे संख्याद्या पंचवेगश्च मानसे। अर्थात स्पर्श संख्या परिमाण पृथक्त्व संयोग विभाग परत्व अपरत्वानि वेगात्मक संस्कारश्चेति नव वायुर्गुणः तत्र स्पर्श विशेषगुणः अन्ये सामान्यगुणः स्पर्श संख्या परिमाण पृथक्त्व संयोग विभाग परत्व अपरत्वानि रूपम वेगाख्य संस्कारो नैमित्तिक द्रवत्वं चेति एकादश तेजो गुणः तत्र स्पर्श रूपे विशेष गुणौ अन्ये सामान्य गुणाः स्पर्श संख्या परिमाण पृथक्त्व संयोग विभाग परत्वापरत्वानि वेगाख्य संस्कार सांसिद्धिक द्रवत्वं गुरुत्वं रूपं रस स्नेहश्चैते चतुर्दश गुणाः जले वर्तन्ते तत्र स्पर्श सांसिद्धिक द्रवत्व रूपरस स्नेह विशेष गुणाः अन्ये सामान्य गुणाः स्पर्श संख्या परिमाण पृथक्त्व संयोग विभाग परत्व अपरत्व वेग नैमित्तिक द्रवत्व गुरुत्व रूपरस गंधाः पृथिव्या गुणाः तत्र स्पर्श रूपरस गंधाः विशेष गुणाः अन्ये सामान्य गुणाः भवन्ति। बुद्धि सुख दुःखेच्छा द्वेष प्रयत्नाः संख्या परिमाण पृथक्त्व संयोग विभागः भावनाख्य संस्कारः धर्म अधर्मश्च एते चतुर्दश गुणाः आत्मनः जीवात्मनः भवन्ति। तत्र बुद्धि सुख दुःखेच्छा द्वेष प्रयत्न भावना धर्माधर्म विशेष गुणाः अन्ये सामान्य गुणाः संख्या परिमाण पृथक्त्व संयोग विभागः पंच काले दिशि च वर्तन्ते एते सामान्य गुणाः काले दिशि च विशेष गुणा न सन्तीति संख्या परिमाण पृथक्त्व संयोग विभागः शब्दश्चेति षट् गुणाः आकाशे वर्तन्ते तत्र शब्दो विशेष गुणाः अन्ये सामान्य गुणाः संख्या परिमाण पृथक्त्व संयोग विभागः बुद्धि इच्छा प्रयत्नश्चेति अष्टौ गुणा ईश्वरे वर्तन्ते तत्र बुद्धि इच्छा प्रयत्न विशेष गुणाः अन्ये सामान्य गुणाः परत्वम अपरत्वम संख्या परिमाण पृथक्त्व संयोग विभागः वेगश्चेति अष्टौ गुणा मनसि वर्तन्ते एते सामान्य गुणाः मनसि विशेष गुणा न भवन्ति।
अनेन प्रकारेण रूप रस गंध स्पर्श बुद्धि सुख दुखेच्छाद्वेष प्रयत्न धर्माधर्म भावनाख्य संस्कार शब्द स्नेह सांस्कृतिक द्रवत्वानि विशेष गुणाः संख्या परिमाण पृथक्त्व संयोग विभाग परत्वापरत्व गुरुत्व नैमित्तिक द्रवत्व वेग स्थिति स्थाप संस्कारा सामान्य गुणा भवन्ति इति वैशेषिक तंत्रे प्रसिद्धा सन्ति। अनेन प्रकारेण वायोर्नवैका दशतेजो गुणा जलक्षिति प्राणभूतां चतुर्दश दिक्कालयो पंच षडेव चांबरे महेश्वरष्टो मनसस्तथैव च इति तर्कालंकारैः यद् व्याख्यानं कारिकामुखेन प्रस्तुतं तद् आधारीकृत्य अत्रापि कस्मिन् द्रव्ये के गुणाः सन्ति तेषाम् अवधारणम् अस्माभिः कृतम्। अनेन प्रकारेण पदार्थानां साधर्म्य वैधर्म्य निरूपणानन्तरं पृथ्वी जल तेज वायु आकाश काल दिग आत्म मनोभेदात् यानि नवद्रव्यानि भवन्ति तेषां नवद्रव्याणां किं साधर्म्यं किं वैधर्म्यम् इति विषयम् अवलम्ब्य अत्र यथामति उपस्थापितं पाठितं च एवञ्च तत्र ये चतुर्विंशति संख्याका गुणा भवन्ति तेषां गुणानां कुत्र कुत्र वा कस्मिन् कस्मिन् द्रव्ये कीदृशी अवस्थिति तदपि अत्र यथा सामर्थ्यम् उपस्थापितम्। एतादृशं द्रव्याणां साधर्म्य वैधर्म्यम् उपस्थाप्य अत्रैव विरमामि। धन्यवादः। नमो नमः।